सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुधधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदम् तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं ज्ञानघनन्त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं व्याधिविनाशदक्षं यद्रुग्युजः सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कार्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रलयप्रगल्भम् यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपदानुगम्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम्। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके